हरिः ॐ। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रः प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्त गोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतम् समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानं भक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनम् सर्वैश्वर्यप्रदं नॄणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीमद्वेङ्कटेशस्तोत्रम् सम्पूर्णम्। श्रीगुरुभ्यो नमः। हरिः ॐ। त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रददसुनखरातारितारातिदूरप्रध्वस्तध्वान्तशान्तप्रविततमनसा भाविता भूरिभागैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समम्
पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेश शक्रोत्कराः। हरिः ॐ। श्रीमद्विष्णुघ्रिनिष्ठा अतिगुणगुरुतमः श्रीमदानन्दतीर्थत्रैलोक्याचार्यपादोज्ज्वलजलजलसत्पांसवोऽस्मान् पुनन्तु। वाचां यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दुज्योत्स्ना भद्रस्मितश्रीधवलितककुभा प्रेमभारं बभार। उत्कण्ठा कुण्ठकोलाहलजवविदिता जस्रसेवानवृद्धप्राज्ञात्मज्ञानधूतां दतमससुमनो मौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रघटनसघटात्कारसङ्घृश्यमाणः प्रान्तः प्राग्र्याङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः। जन्मादिव्याध्युपाधिप्रतिहतिविरहप्रापगाणां गुणानामग्र्याणामर्पगाणां चिरमुदितचिदानन्दसन्दोहदानाम् एतेषामेष दोषप्रमुषितमनसां द्वेषिणां दूषकाणां दैत्यानामार्तिमन्दे तमसि विदधतां संस्तवेनास्मि शक्तः। अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्रद्युमणिफणिवयो नायकाद्यैर्याद्य मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारं पातारं पारमेष्ठ्यं पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजेयोऽभ्युदितदिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योद्धार्यां गदाग्र्यामयमिह सुमतिं वायुदेवो विदद्यादध्यात्मज्ञाननेता यतिवरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमदसदयस्नेहः साम्बुपूरप्रोद्यद्विद्यानवद्यद्युतिमणिकिरणः श्रेणिसम्पूरिताशः श्रीवत्साङ्काधिवासोचिततरसरलः श्रीमदानन्दतीर्थः क्षीराम्भोधिर्विविन्द्याद्भवदनभिमतं भूरि मे भूतिहेतुः। मूर्धन्येषोऽञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाशच्छेत्रे दात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्विभर्त्रे अत्यन्तं सन्ततं त्वं प्रदिशपदयुगे हन्त सन्तापभाजामस्माकं भक्तिमेकां भगवत उत ते माधवस्याथवायोः साभ्रोष्णाभीषु शुभ्रप्रभमभयनभो भूरि भो भृद्विभूतिभ्राजिष्णुर्भूर्भूणां भवनमपि विभो भेदि बभ्रे बभूवे येन भ्रो विभ्रमस्ते भ्रमयत सुभृशं बभ्रुवद्धुर्भृताशां भ्रान्तिर्भेदावभासस्त्विति भयमपि भोर्भोक्षतो मायि भिक्षून् ये मुम्भावं भजन्ते सुरमुखसुजनाराधितं ते तृतीयं भासन्ते भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेशाः वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभा श्लेषसम्मोदसान्द्रा आनन्दान् मन्दमन्दा ददति मरुतः कुन्दमन्दारनन्द्या भक्ता मोदां दधाना मृदुपदमुदितोद्गीतकैः सुन्दरेण वृन्दैरावन्द्यमुक्ते द्वहिमगुमदनाहीन्द्रदेवेन्द्रसेव्ये मोकुन्दे मन्दिरेऽस्मिन्नविरतमुदयन्मोदिनां देवदेव
उत्तप्ताच्युत्कटत्विट् प्रकटकटकटध्वानसङ्घट्टनोद्यद्विद्युज्जोडस्फुलिङ्गप्रकरविकिरणोत्क्वाथिते बाधिताङ्गान् उद्गाढम् पात्यमाना तमसि ततैतः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राव्णाम् गरिम्णा क्लपयति हि भवद्वेषिणो विद्वदाद्या अस्मिन्नस्मद्गुरूणाम् हरिचरणचिरध्यानसन्मङ्गलानाम् युष्माकम् पार्श्वभूमिम् धृतरणरणिकस्वर्गिसेव्याम् प्रपन्नः यस्तूदास्ते सास्ते अधिभौमसुलभक्लेशनिर्मोकमस्तप्रायानन्दम् कथञ्चिन्नवसति सततम् पञ्चकष्टेति कष्टे शुच्चामान् वृक्षरक्षोरधकरणकरक्षुण्णवीक्षोभिताक्षानामज्ञानन्धकूपे क्षुरमुखमुखरे पक्षिभिर्विक्षताङ्गान् पूयासृन्मूत्रविष्ठा पिङ्गुलकलिले तत्क्षणा क्षिप्तशक्त्या जस्त्रौ व्रातार्दितांस्तद्विषोपजयते वज्रकल्पाजलूकाः मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन्नजरजरैतर्जन्ममृत्यामयानाम् गोविन्दे देहि भक्तिम् भवति च भगवन्नोर्जिताम् निर्निमित्ताम् निर्व्याजाम् निश्चलाम् सद्गुणगणप्रदीम् शाश्वतीमाशु देव विष्णोरत्युत्तमत्वादखिलगुणगणैस्तत्र भक्तिम् गरिष्ठामाश्लिष्ठे श्रीधराभ्याममुमथ परिवारात्मना सेवकेषु यः सन्धत्ते विरिञ्चिश्वसन विहगपानन्तरुद्रेन्द्रपूर्वेष्वाध्यायम् स्तारतम्यम् स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञान्मुक्तिभाजः सुखयसि हि गुरो योग्यता तारतम्यादाधत्से मिश्रबुद्धिं स्त्रिदिवनिरयभो गोचरान् नित्यबद्धान् तामिस्रान्तादिकाख्ये तमसि सुबहुलं दुःखयस्यन्यथा ज्ञान् विष्णोराज्ञाभिरित्थं श्रुतिशतमितिहासादि चाकर्णयामः वन्देऽहं तं हनुमानिति महितमहापौरुषो बाहुशाली ख्यातस्ते ग्र्योऽवतारः सहितैः बहु ब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वानहरहितं निर्दहं देहवाचामम्मो मोहापहो यः स्पृहयति महतीं भक्तिमद्यापिरामे प्राक्पञ्चाशत्सहस्रैर्व्यवहितममितं योजनैः पर्वतं त्वं यावत् सञ्जीवनाद्यौषधनिधिमनिकप्राणलङ्कामनीषी अद्राक्षेदुत्पतन्तं तत उत गिरिमुत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्घ्रौ प्रणतमपि तदैकक्षणे त्वां हि लोकः क्षिप्तपश्चात् सलीलं शतमतुलमते योजनानां स उच्चस्तावद्विस्तारवांश्चापि फललवैव विग्रहबुद्ध्या त्वयातः स्वस्वस्थानस्थिताति स्थिरशकलशिलाजालसंश्लेषनष्टच्छेदाङ्कप्रागिवाभूत् कपिवरवपुषस्तेन नमः कौशलाय दृष्ट्वा दृष्टाधिपोरस्फुरितकनकसद्वर्णघृष्टास्तिकूटं निष्पिष्टं हाटकाद्रिप्रकटतटतटाकातिशङ्को जनोऽभूत् येनाजौ रावणारिप्रियनटनपटुर्मुष्टिरिष्टं प्रदेष्टुं किं नेष्टे मे सतेष्टा पदकटकतटित्कोटिभानुष्टकाष्ठः देव्या देशप्रणीतिद्रुहिणहरवरावध्यरक्षो विघाताद्यासेव्यो दद्दयार्द्रः सहभुजमकरो रामनामा मुकुन्दः दुष्प्रापे पारमेष्ठे करतलमतुलं मूर्ध्नि विन्यस्य धन्यं तन्वन् भूय प्रभूत प्रणय विकसिताब्जेक्षणस्त्वेक्षमाणः जज्ञे निघ्नेन विघ्नो बहुलबलवकध्वंसनाद्येन शोचद्विप्रानुक्रोशपाशैरसुविधृतिसुखस्येकचक्राजनानाम् तस्मै ते देवकुर्मः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मदीनां प्रथममथ च यो नर्मणा निर्ममाथ
निर्वृद्धन् अत्ययत्नं विचरपरजरासन्धकायास्ति सन्धिं युद्धे त्वं स्वध्वरे वा पशुमिव दमयन् विष्णुपक्षद्विडेशम् यावत् प्रत्यक्षभूतं निखिलमखभुजं तर्पयामासितासौ तावत्यायोजितृप्त्या किमुवत भगवन् राजसूयाश्वमेधे श्वेलाक्षीनाट्टहासं तवर्णमलिहन्नुद्गदोद्दामबाहो बाह्वक्षोहिण्यनेकक्षपणसुनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं चकर्थः स्वयमयमथ संवक्तुमानन्दतीर्थः श्रीमन्नामन् समर्थस्तोऽपि वयोः पादपद्मं प्रपद्ये दृश्यन्तीं हृद्रुहं मां धृतमनिलबलाद्रावयन्तीमविद्या निद्रामिद्राव्यसद्यो रचनपटुमथा पाद्यविद्यासमुद्र वाग्देवी सासु विद्या द्रविणदविदिता द्रौपदी रुद्रपत्न्याद्युद्रिक्ताद्रागभद्राद्रहयतुदयिता पूर्वभीमाग्नयाते याभ्यां शुश्रूषुरासीः कुरुकुलजनने क्षत्रविप्रोदिताभ्यां ब्रह्मभ्यां ब्रह्मिताभ्यां चितिसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषाद्विवचनविषयाभ्यामुभाभ्याममोभ्यां तुभ्यं चक्षेमदेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु गच्छन् सौगन्धिकार्थं पदि सानुमतः पुच्छमच्छस्य भीमः प्रोद्धर्तुं नाशकत्सत्त्वमुमुरोपुषा भीषयामास चेते पूर्णज्ञानोजसोस्ते गुरुतमोपुषो श्रीमदानन्दतीर्थक्रीडामात्रं तदेतत्प्रमददसुधियां मोहकद्वेषभाजाम् बह्वीकोटेरडेककुटिलकटुमतेनुत्कटाटोपकोपां द्राक्षत्वं सत्वरत्वाच्चरणदगदया पोथयामास थारीम् उन्मथ्या तथ्यमिथ्या त्ववचनवचनानुत्पतस्थांस्तथान्यान् प्रायच्छस्वप्रियायै प्रियतमकुसुमं प्राणतस्मै नमस्ते देहादुत्क्रामितानामधिपतिरसतामक्रमाद्वक्रबुद्धिः क्रुद्धः क्रोधेकवश्यक्रिमिरिव मणिमान् दुष्कृति निष्क्रियार्थम् चक्रे भूचक्रमेत्यक्रगचमिव सतां चेतसः कष्टशास्त्रं दुस्तर्कं चक्रपाणेर्गुणगणविरहं जीवतां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयपुनरैरादृतो नैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विततमिति केशपाषण्डवादः तद्युक्त्या भासजालप्रसरविशतरोद्दाहदक्षप्रमाणज्वालामालाधराग्निः पवनविजयते देवतारस्तृतीयः आक्रोशन्तो निराशा भयभरविवशस्वाशयाश्चिन्नदर्पा वाशन्तो देशनाशस्थितिबतकुदियां नाशमाशादशाशो धावन्तो श्लीलशीला वितथशपथशापा शिवा शान्तशौर्या त्वद्व्याख्या सिंहनादे सपदि ददृशिरे मायिगो मायवस्ते त्रिष्वप्येवावतारेश्वरिभिरपगृणं हिंसितो निर्विकारः सर्वज्ञः सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः स्वच्छः स्वच्छन्दमृत्युः सुखयसि सुजनं देवकिं चित्रमत्र त्राता यस्य त्रिधामा जगदुतवशगं किङ्करा शङ्कराद्याः उद्यन्मन्दस्मितश्री मृदुमधुमधुरालापपीयूषधारा पूरासे कोपशान्ता सुखसुजनमनोलोचना पीयमानम् सन्द्रक्षे सुन्दरं सन्दुहदिह महदानन्दमानन्दतीर्थः श्रीमद्भक्तेन्द्रबिम्बं दुरितनुदुरितं नित्यदाहं कदा नो प्राचीनाचीर्णपुण्यो च चतुरतराचारतश्चारुचित्तानत्युच्चां रोचयन्तीं श्रुतिचितवचना श्रावकाञ्चोद्यचुञ्चून् व्याख्यामुत्खातदुःखां चिरमुचितमहाचार्यचिन्तारतांस्ते चित्रां सच्छास्त्रकर्तश्चरणपरिचरान् श्रावयास्मांश्च किञ्चित् पीठे रत्नोपकृप्ते रुचिररुचिमणिज्योतिषा सन्निषण्णं ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्या हि विद्या
सेवन्ते मूर्तिमत्यः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंसत्स्वपि तव भगवन्नर्तितद्यो वधूषो सानुक्रोशैरजस्रं जनिमृतिनिरयाद्योर्मिमाला विलेऽस्मिन् संसाराब्धौ निमग्नान् शरणमशरणानुच्चतो वीक्षजन्तु युष्माभिप्रार्थितः सञ्जलनिधिशयनः सत्यवत्यां महर्षेर्व्यक्तश्चिन्मात्रमूर्तिर्न खलु भगवतः प्राकृतो जातु देहः अस्तौ व्यस्तं समस्तश्रुतिगतमदमैरत्नपूगं यथान्धैरर्थं लोकोपकृत्यै गुणगणनिलयः सूत्रयामास कृत्स्नम् योऽसौ व्यासाभिधानस्तमामारहर्भक्तितस्त्वत्प्रसादात् सद्यो विद्योपलब्धे गुरुतमगुरुं देवदेवं नमामि आज्ञामन्येरधार्यां शिरसि परिसरद्रश्मिकोटीरकोटो कृष्णस्याक्लिष्टकर्मा ददनुसरणादर्थितो देवसङ्घैः भूमावागत्य भूमन्न सुकरमकरोर्ब्रह्मसूत्रस्य भाष्यं दुर्भाष्यं विस्यतस्योर्मणिमत उदितं वेदसद्युक्तिभिस्त्वम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः पारिव्राज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यग् व्यतनुत च भवान् भारतार्थप्रकाशम् वन्दे तन्त्वासु पूर्णप्रमतिमनुदिना सेवितं देववृन्दैर्वन्दे वन्दारुमीशे श्रियौतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनी सत्सरितमलजलासेकसाधिक्यसङ्गं वन्देऽहं देवभक्त्या भवभयदहनं सज्जनान्मोदयन्तम् सुब्रह्मण्याख्यसूरे सुरैतसुभृशं केशवानन्दतीर्थः श्रीमत्पादाब्जभक्तस्तुतिमकृतहरेर्वायुदेवस्य चास्य तत्त्वादार्चादरेण ग्रथितबदलसन्मालया त्वेतया ये सम्राध्यामो नमन्ति प्रततमतिगुणा मुक्तिमेते वृजन्ति त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रददसुनखरातारितारातिदूरप्रध्वस्तध्वान्तशान्तप्रविततमनसा भाविता भूरिभागैः लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेश शक्रोत्कराः इति श्रीमत्कविकुलतिलक त्रिविक्रमपण्डिताचार्य विरचिता श्रीहरिवायुस्तुतिः सम्पूर्णम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवर्षे अनुष्टुप्-छन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणायेति कीलकम् श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः। ॐ नारायणः परं ज्योतिरित्यङ्गुष्टाभ्यां नमः। ॐ नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः। ॐ नारायणः परो देव इति मध्यमाभ्यां नमः। ॐ
ॐ नारायणः परो ध्यातेति अनामिकाभ्यां नमः। ॐ नारायणः परं धामेति कनिष्ठिकाभ्यां नमः। ॐ नारायणः परो धर्म इति करतलकरपृष्ठाभ्यां नमः। ॐ नारायणः परं ज्योतिरिति हृदयाय नमः। ॐ नारायण परं ब्रह्मेति शिरसे स्वाहा। ॐ नारायण परो देव इति शिखाये वौषट्। ॐ नारायण परो ध्यातेति कवचाय हुम्। ॐ नारायण परं धामेति नेत्राय वषट्। ॐ नारायण परो धर्मेति अस्त्राय फट्। ॐ ऐन्द्रादिदशदिशम् ॐ नमः सुदर्शनाय सहस्रारहुं फट्। बध्नामि नमश्चक्राय स्वाहा। ध्यानम् उद्यद्भास्वत्समाभासश्चिदानन्दैकदेहवान् चक्रशङ्खगदा पद्माधरो ध्येयोऽहमीश्वरः। लक्ष्मीधराभ्यामाश्लिष्टः स्वमूर्तिगणमध्यगः। ब्रह्मवायुशिवायीश विपैशक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषशक्तिमान्। मूर्तयोश्चावपि ध्येयाश्चक्रशङ्खवराभयैः उद्यदादित्यसङ्काशं पीतवाससमच्युतम्। चक्रशङ्खगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नमो नारायणाय। ॐ मूलाष्टकम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः। नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायण परो देवो धाता नारायणः परः। नारायण परो ध्याता नारायण नमोऽस्तु ते। नारायण परं धाम ध्यानं नारायणः परः। नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायण परो वैद्यो विद्या नारायणः परः। विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्धरः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजश्चन्द्रो नारायणः परः। वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्य स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम्। सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। ॐ नमो नारायणाय स्वाहा इति मूलाष्टकम्। प्रार्थनादशकम्। नारायणस्त्वमेवासि दहराख्ये हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनम्। नानोपासनमार्गाणां भावहृद्भावबोधकः। भावार्थकृद्भावभूतो भावसौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी।
त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यरूपकम् यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेवाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाप्यहं न सृष्टश्चेन्न स्यात् तव दयालुता आमयो नैव सृष्टश्चेदौषधस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमिति द्वयम् यः पठे शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वदा एतत् सम्पुटितं स्तोत्रं सर्वकर्मफलप्रदम् लक्ष्मीहृदयकं चैव तथा नारायणात्मकम् जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयामादौ जप्त्वा ततः परम् लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीस्तवं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितम् तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभम् सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति मुख्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकम् भूतपैशाचवेतालभयं तत्र न जायते लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयम् सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके सर्वां सिद्धिं लभेन्नरः इति अथर्वणरहस्ये नारायणहृदयं सम्पूर्णम्। पालयाच्युत पालया जित पालया कमलालया लीलया धृतभूधराम्बुरोदरस्वजनोदरा मध्वमानस पद्मभानुसमं स्मर प्रतिमं स्मर स्निग्धनिर्मलशीतकान्तिरसन्मुखं करुणोन्मुखम् हृद्यकम्बुसमानकन्धरमक्षयं दुरिताक्षयम् स्निग्धसंस्तुतरूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालया जित पालया कमलालया लीलया धृतभूधराम्बुरोदरस्वजनोदरा अङ्गदादिसुशोभिपाणियुगेन संक्षुभितेन तुङ्गमाल्यमणीन्द्रहारसरोरसं खलनीरसम्
मङ्गलप्रदमन्थदाम विराजितं भजताजितं तं गृणे वररूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदरस्वजनोदरा इनरम्यतनूदरं भज हे मनः शुभ हे मनः स्वानुभावनिदर्शनाय दिशं तमर्थिसुशन्तमम् आनतोऽस्मि निजार्जुन प्रियसाधकं खलबाधकम् हिनतोज्झितरूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदरस्वजनोदरा हैमकिङ्किणिमालिकारशनाञ्चितं तमवञ्चितं कम्रकाञ्चनवस्त्रचित्रकटिं घनप्रभया घनम् नम्रनागकरोपमोरुमनामयं शुभदीमयं नौम्यहं वररूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदरस्वजनोदरा वृत्तजानुमनोज्ञजङ्घममोहदं परमोहदम् रत्नकल्पनखद्विषाहृतहृत्तमस्ततिमुत्तमम् प्रत्यहं रचितार्चनं रमया स्वया गतया स्वयं चित्तचिन्तय रूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदरस्वजनोदरा चारुपादसरोजयुग्मरुचामरोच्चय चामरो दारमूर्धजभानुमण्डलरञ्जकं कलिभञ्जकम् वीरतोचितभूषणं वरनूपुरं स्वतनूपुरं धारयात्मनि रूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदर स्वजनोदरा शुष्कवादिमनोति दूरतरागमोत्सवदागमम् सत्कवीन्द्रवचो विलासमहोदयं महितोदयम् लक्षयामि यतीश्वरैः कृतपूजनं गुणभाजनम् धिकृतोपमरूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया लीलया धृतभूधराम्बुरुहोदरस्वजनोदरा नारदप्रियमाविशाम्बुरुहेक्षणं निजरक्षणम् तारकोपमचारुदीपचयान्तरे गतचिन्तरे धीरमानसपूर्णचन्द्रसमानमच्युतमानमा द्वारकोपमरूप्यपीठकृतालयं हरिमालयम् पालयाच्युत पालयाजित पालया कमलालया
लीलया धृतभूधराम्बुरुहोदर स्वजनोदरा रूप्यपीठकृतालयस्य हरे प्रियं दुरिताप्रियम् तत्पदार्चकवादिराजयतीरितं गुणपूरितम् गोप्यमष्टकमेतदुच्चमुदे ममास्त्विह निर्ममा प्राप्य शुद्धफलाय तत्र सुकोमलं हृतधीमलम् पालयाच्युत पालयाजितपालया कमलालया लीलया धृतभूधराम्बुरुहोदर स्वजनोदरा लीलया धृतभूधराम्बुरुहोदर स्वजनोदरा लीलया धृतभूधराम्बुरुहोदर स्वजनोदरा